श्री स्वामी समर्थ. जय जय स्वामी समर्थ. आषाढी एकादशीच्या आपल्या सर्वांना खूप खूप शुभेच्छा. आपल्या सर्वांचं लाडकं दैवत श्री विठ्ठलाचा महामंत्र पठण श्रवण करा. या मंत्राचा अर्थ असा आहे, श्री वत्सम धारेन. श्री वत्स नावाचं जे चिन्ह आहे, माता लक्ष्मीचं प्रतीक आहे, अत्यंत शुभ चिन्ह हे ज्यानं आपल्या वक्षे मुक्ता, म्हणजेच आपल्या वक्षस्थळी छातीवरती धारण केलं आहे. कसं धारण केलं आहे? तर मोत्यांच्या माळेसारखं, षडाक्षरी मंत्रासारखं. असं विठुरायाच्या दिव्य स्वरूपाचं वर्णन या मंत्रामध्ये केलं आहे. चला, मंत्र पठण करूया. श्रीवत्सं धारेन वक्षे मुक्ता माला षडाक्षरम. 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 श्रीवत्सं धारेन वक्षे मुक्ता माला षडाक्षरम्। श्रीवत्सं धारेन् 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 वक्षे मुक्ता माला षडाक्षरम्।